మా ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేయండి లేటెస్ట్ అప్డేట్స్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి ततो युद्धपरिश्रान्तम् ततो युद्धपरिश्रान्तम् समरे चिन्तयास्तितम् समरे चिन्तयास्तितम् रावणम् चाग्रतो दृष्ट्वा रावणम् चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् युद्धाय समुपस्थितम् ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च दैवतैश्च समागम्य समागम्य द्रष्टुमभ्यागतोरणम् द्रष्टुमभ्यागतोरणम् उपागम्या उपागम्य ब्रवीद्रामा ब्रवीद्रामा अगत्स्यो अगत्स्यो भगवान् ऋषिः भगवान् ऋषिः दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्या ब्रवीद्रामा मगत्स्यो भगवान् ऋषिः राम राम महाबाहो राम राम महाबाहो शृणु गुह्यं सनातनम् शृणु गुह्यं सनातनम् येन सर्वा नरीन्वत् वत्स येन सर्वा नरीन्वत्स समरे विजयिष्यसि समरे विजयिष्यसि राम राम महाबाहो शृणु सनातनं येन सर्वा नरीन्वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् जयावहं वहम् जपे नित्यम् अक्षयम् परमम् शिवम् अक्षयम् परमम् शिवम् आदित्यहृदयम् पुण्यम् सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम् सर्वमङ्गल सर्वमङ्गल माङ्गल्यम् माङ्गल्यम् सर्वपाप सर्वपाप प्रणाशनम् प्रणाशनम् चिन्ताशोक चिन्ताशोक प्रसमन प्रसमन आयुर्वर्धन आयुर्वर्धन उत्तमम् सर्वमङ्गलमाङ्गल्यम् सर्वपापप्रणाशनम् चिन्ताशोकप्रशमन आयुर्वर्धनमुत्तमम् रश्मिमन्तम् रश्मिमन्तम् समुद्यन्तम् समुद्यन्तम् देवासुर देवासुर नमस्कृतम् नमस्कृतम् पूजयस्व पूजयस्व विवस्वन्तं विवस्वन्तं भास्करम् भास्करं भुवनेश्वरं भुवनेश्वरम् रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व भास्करं भुवनेश्वरं सर्वदेवात्मको सर्वदेवात्मको हेष तेजस्वी एष तेजस्वी रश्मिभावनः रश्मिभावनः एष देवासुरगणान् एष देवासुरगणान् लोकान् पाति गभस्तिभिः लोकान् पाति गभस्तिभिः सर्वदेवात्मको हेष तेजस्व स्वीरश्मिभावनः येष देवासुरगणान् लोकान् पाति गभस्थिभिः एष ब्रह्मा च एष ब्रह्मा च विष्णुश्च विष्णुश्च शिवस्कन्दः शिवस्कन्दः प्रजापतिः प्रजापतिः महेन्द्रो महेन्द्रो दनदः कालो, कालो यमः सोमो यमः सोमो ह्यपां पतिः यपां पतिः एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः कालो यमः सोमो ह्यपाम्पतिः Pitaro vas साध्या पितरो वसवः साध्य यस्विनौ मरुतो मनुः यस्विनौ मरुतो मनुः वायुर्वह्निः वायुर्वह्निः प्रजाप्राणा प्रजाप्राण ऋतुकर्ता प्रभाकरः ऋतुकर्ता प्रभाकरः पितरो वसवः साध्या ह्यस्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् खगः पूषा गभस्तिमान् सुवर्णसदृशो भानु सुवर्णसदृशो हिरण्यरेतादिवाकरः हिरण्यरेतादिवाकरः आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशोभानुर्हिरण्यरेतादिवाकरः हरिदस्वः हरिदस्वः सहस्राचिः सहस्राचिः सप्त सप्तिर् सप्त सप्ते मरीचिमान् मरीचिमान् तिमिरोन्मदनः शम्भु तिमिरोन्मदन शम्भु स्वष्टा मार्ताण्ड अंशुमान् मार्ताण्ड अंशुमान् हरिद स्वः सहस्राक्षिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भु स्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः हिरण्यगर्भः शिशिर स्तपनो स्तपनो भास्करो रविः भास्करो रविः अग्निगर्भो अग्निगर्भो दितेः पुत्र तेः पुत्रः शङ्खः शङ्खः शिशिरनाशनः शिशिरनाशनः हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भो दितेः पुत्रः शङ्खः शिशिरनाशनः व्योमनाथ व्योमनाथ स्तमो भेदी स्तमो भेदी ऋग्यजुः ऋग्यजुः सामपारगः सामपारगः घनवृष्टि घनवृष्टि प्रपां मित्रो पां मित्रो विन्ध्यवीथि विन्ध्यवीथि प्लवङ्गमः प्लवङ्गमः व्योमनाथस्तमो भेदि ऋग्यजुह्सामपारगः विंध्यवीथी मित्रो विन्ध्यवीथी प्लवङ्गमः आतपी आतपी मण्डली मृत्युः मण्डली मृ मृत्यु पिङ्गलः सर्वतापनः पिङ्गलः सर्वता कविर्विश्वो कविर्विश्वो महातेजा महातेज रक्तः सर्वभवोद्भवः रक्तः सर्वभवोद्भवः आतपी मण्डली मृत्युः पिङ्गल सर्वतापनः कविर्विश्वो महातेज रक्तः सर्वभवोद्भवः नक्षत्रग्रहताराण नक्षत्रग्रहताराण मधिपो विश्वभावनः मधिपो विश्वभावनः तेजसामपि तेजस्वी तेजसामपि तेजस्व स् द्वादशात्मनमोऽस्तु ते द्वादशात्मनमोऽस्तु ते नक्षत्रग्रहताराण मधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मनमोऽस्तु ते नमः पूर्वाय नमः पूर्वाय गिरये गिरये पश्चिमे पश्चिमे गिरये नमः गिरये नमः ज्योतिर्गणानां पतये ज्योतिर्गणानां पतये दिनाधिपतये नमः दिनाधिपतये नमः नमः पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जय भद्राय जयाय जय भद्राय हर्यस्वाय नमो नमः हर्यस्वाय नमो नमः नमो नमः सहस्रांसो नमो नमः सहस्रांसो आदित्याय नमो नमः जयाय जय भद्राय हर्यस्वाय नमो नमः नमो नमः सहस्रांसो आदित्याय नमो नमः नम उग्राय वीराय नम उग्राय वीराय सारङ्गाय नमो नमः सारङ्गाय नमो नमः नमः पद्मप्रबोधाय नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः मा... मार्ताण्डाय नमो मा... मार्ता नमः नम उग्राय वीराय सारङ्गाय नमो नमः नमः नमाह पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय ब्रह्मेशानाच्युतेशाय सूर्यादित्य त्यवक्षसे सूर्यादित्यवचे भास्वते सर्वभक्षाय भास्वते सर्वभक्षाय रौद्राय वपुषे नमः रौद्राय वपुषे नमः ब्रह्मेशानाच्युतेशाय सूर्यादित्यवचसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय तमोग्नाय हिमग्नाय हिमग्नाय शत्रुघ्नाय शत्रुघ्नाय मितात्मने मितात्मने कृतघ्नघ्नाय कृतघ्नग्नाय देवाय देवाय ज्योतिषां पतये नमः ज्योतिषां पतये नमः तमोग्नाय हिमग्नाय शत्रुघ्नायामितात्मने कृतग्नग्नाय देवाय पतये नमः तप्तचामीकराभाय प्तचामीकराभाय वह्नये विश्वकर्मणे वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे रुचये लोकसाक्षिणे तप्तचामीकराभाय वह्नये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे नासयत्येषयत्येष वैभूतम् तदेव सृजति प्रभुः सृजति प्रभुः पायत्येषयत्येष तपत्येष तपत्येष वर्षत्येष वर्षत्येष गभस्थिभिः गभस्थिभिः नाशयत्येष वैभूतम् तदेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः एष सुप्तेषु ती जागर्ती भूतेषु भूतेषु परिनिष्ठितः परिनिष्ठितः एष एवाग्निहोत्रम् च एष एवाग्निहोत्रम् च फलम् चैवाग्निहोत्रिणां फलम् चैवाग्निहोत्रिणां एष सुप् तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम् वेदाश्च वेदाश्च क्रतवश्चैव क्रतवश्चैव क्रतूनां रतूनां फलमेव च फलमेव च यानि कृत्यानि यानि कृत्यानि लोकेषु लोकेषु सर्व एष रविः प्रभुः रविः प्रभुः वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः येन मापत्सु येन मापत्सु कृषु कृच्छ्रेषु कान्तारेषु भयेषु च कान्तारेषु भयेषु च कीर्तयन् पुरुषः कीर्तयन्पुरुषः कीर्तयन्पुरुषः कश्चिन्नावसीदधि कश्चिन्नावसीदधि राघव राघव येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदधि राघव पूजयस्वैना पूजयस्वैना एकाग्रो एकाग्रो देवदेवम् देवदेवम् जगत्पतिम् जगत्पतिम् एतत्त्रिगुणितम् एतत्त्रिगुणितम् जप्त्वा जप्त्वा युद्धेषु विजयिष्यसि युद्धेषु विजयिष्यसि पूजयस्वै नमेकाग्रो देवदेवं जगत्पतिम् एतत् जप्त्वा जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे अस्मिन् क्षणे महाबाहो महाबाहो रावणम् रावणम् त्वम् वदिष्यसि त्वम् वदिष्यसि एवमुक्त्वा एवमुक्त्वा तदागत्यो तदागत्यो जगामच यथागतम् जगामच यथागतम् अस्मिन् क्षणे महाबाहो रावणम् त्वम् वधिष्यसि एवमुक्त्वा तदागत्स्यो जगाम च यथागतम् एतच्छ्रुत्वाुत्वा नष्टशोको भवत् तदा नष्टशोको भवत्तदा धारयामास धारयामास सुप्रीतो सुप्रीतो राघवः राघवः प्रयतात्मवान् प्रयतात्मवान् एतच्छ्रुत्वा महातेज नष्टशोको भवत्तदा धारयामास सुप्रीतो राघवः प्रयतात्मवान् आदित्यम् आदित्यम् तु परम् हर्षमवाप्तवान् परम् हर्षमवाप्तवान् त्रिराजम्य त्रिराजम्य शुचिर्भूत्वा शुचिर्भूत्वा धनुरादाय वीर्यवान् धनुरादाय वीर्यवान् आदित्यं प्रेक्ष्य जप्त्वा तु परम् हर्षमवाप्तवान् त्रिराचम्यशुचिर्भूत्वा धनुरादाय वीर्यवान् रावणम् रावणम् प्रेक्ष्य प्रेक्ष्य हृष्टात्मा हृष्टात्मा युद्धाय युद्धाय समुपागमत् समुपागमत् सर्वयत्नेन सर्वयत्नेन महता महता धृतोभवत् धृतो भवत् भवत। रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य भवत। अथ अथ रविरवद रविरवद निरीक्ष्य निरीक्ष्य रामम् रामम् मुदितमनाः मुदितमनाः परमम् परमम् प्रहृष्यमाणः प्रहृष्यमाणः निसिचरपति निसि संक्षयम् संक्षयम् विदि मिलित्वा सुरगण सुरगण मध्यगतो मध्यगतो वचस्त्वरेति वचस्त्वरेति अथरविरवद विरवद निरीक्ष्य रामम् मुदितमनाः परमम् प्रहृष्यमाणः निशिचरपति संक्षयम् विदित्वा सुरगण मध्यगतो वचस्त्वरेति इति आदित्यहृदयं सम्पूर्णम्